ॐ श्री अश्वत्थस्तोत्रम्। श्रीनारद उवाच अनायासेन लोकोऽयं सर्वान् कामानवाप्नुयात् सर्वदेवात्मकं चैकं तन्मे ब्रूहि पितामह। ब्रह्मोवाच शृणुदेव मुने सुवत्थं शुद्धं सर्वात्मकं तरुं यत्प्रदक्षिणतो लोकः सर्वान् कामान् समंस्नुते। अश्वत्था दक्षिणे रुद्रः पश्चिमे विष्णुरास्थितः ब्रह्मा चोत्तरदेशस्थः पूर्वे त्विन्द्रादिदेवताः। स्कन्धोपस्कन्धपत्रेषु गोविप्रमुनयस्तथा मूलं वेदः पयो यज्ञः संस्थिता मुनिपुङ्गव। पूर्वादिदिक्षु संयाता नदी नदशरोब्धयः तस्मात् सर्वप्रयत्नेन यश्वत्थं संश्रयेद् बुधः। त्वं क्षीर्यफलकश्चैव शीतलश्च वनस्पते त्वामाराध्य नरो विन्द्यात् दैहिकामुष्मिकं फलम्। चलद्दलाय वृक्षाय सर्वदाश्रितविष्णवे बोधिसत्वाय देवाय यश्वत्थाय नमो नमः। अश्वत्थ यस्मात् त्वयि वृक्षराज नारायणस्तिष्ठति सर्वकाले अतः श्रुतस्त्वं सततं तरूणां धन्योऽसि चारिष्टविनाशकोऽसि। क्षीरदस्त्वं च येनेह येन श्रीस्त्वां निषेवते सत्येन तेन वृक्षेन्द्र मामपि श्रीर्निषेवताम्। एकादशात्मरुद्रोऽसि वसुनाथ शिरोमणिः नारायणोऽसि देवानां वृक्षराजोऽसि पिप्पल। अग्निगर्भः समीगर्भो देवगर्भः प्रजापतिः हिरण्यगर्भो भूगर्भो यज्ञगर्भो नमोऽस्तुते। आयुर्बलं यशो वर्चः प्रजा पशुवसूनि च ब्रह्म प्रज्ञां च मेधां च त्वं नो देहि वनस्पते। सततं वरुणो रक्षे त्वामारादृष्टिराश्रयेत् परितस्त्वां निषेवन्तां तृणानि सुखमस्तु ते। अक्षिस्पन्दं भुजस्पन्दं दुःस्वप्नं दुर्विचिन्तनं शत्रूणां च समुत्थानं यश्वत्थ शमयप्रभो। अश्वत्थाय वरेण्याय सर्वेश्वर्यप्रदायिने नमो दुःस्वप्ननाशाय सुस्वप्नफलदायिने। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः। यं दृष्ट्वा मुच्यते रोगैः स्पृष्ट्वा पापैः प्रमुच्यते यदाश्रयात् चिरञ्जीवी तमस्वत्थं नमाम्यहम्। अश्वत्थ सुमहाभाग सुभग प्रियदर्शन इष्टकामांश्च मे देहि शत्रुभ्यस्तु पराभवम्। आयुः प्रजां धनं धान्यं सौभाग्यं सर्वसम्पदं देहि देव महावृक्ष त्वामहं शरणं गतः। ऋग्यजुः श्याममन्त्रात्मा सर्वरूपी परात्परः अश्वत्थो वेदमूलोऽसा वृषिभिः प्रोच्यते सदा। ब्रह्मः गुरुः चैव दरिद्रो व्याधिपीडितः आवृत्य लक्षसंख्यं तत्स्तोत्रमेतत्सुखी भवेत्। ब्रह्मचारी हविष्यासि त्वदहशायि जितेन्द्रियः पापोपहत चित्तोऽपि व्रतमेतत्समाचरेत्। एकहस्तं द्विहस्तं वा कुर्याद् गोमयलेपनम् अर्चेत् पुरुषसूक्तेन प्रणवेन विशेषतः। मौनी प्रदक्षिणं कुर्यात् प्रागुप्तफलभाग् भवेत्। विष्णोर्नाम सहस्रेण यच्युतस्यापि कीर्तनात् पदे पदान्तरं गत्वा करचेष्टा विवर्जितः। वाचा स्तोत्रं मनोध्याने चतुरङ्गं प्रदक्षिणम् अश्वत्थः स्थापितो येन तत्कुलं स्थापितं ततः। धनायुषां समृद्धिस्तु नरकात् तारयेत् पितॄन् अश्वत्थमूलमाश्रित्य शाकान्नोदकदानतः। एकस्मिन् भोजिते विप्रे कोटिब्राह्मणभोजनम् अश्वत्थमूलमाश्रित्य जपहोमसुरार्चनात् अक्षयं फलमाप्नोति ब्रह्मणो वचनं यथा।
एवमा सुवासितो सुवत्थः सदा सुवासाय कल्पते यज्ञार्थं क्षेदिते सुवत्थे यक्षयं स्वर्गमाप्नुयात् क्षिन्नो येन वृथा सुवत्थश्चेदितः पितृदेवताः अश्वत्थः पूजितो यत्र पूजितः सर्वदेवताः। ॐ श्री हनुमत्स्तोत्रम्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटिन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभव पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजाद्रैर्लवणजलनिधे लङ्घने दीक्षितो यः वीर श्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धिं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणाद् भवेत्। ॐ अनायासेन लोकोऽयं सर्वान् कामान् अवाप्नुयात् सर्वदेवात्मकं चैकं तन्मे ब्रूहि पितामह। ब्रह्मोवाच शृणुदेव मुने सुवत्थं शुद्धं सर्वात्मकं तरुं यत्प्रदक्षिणतो लोकः सर्वान् कामान् समंश्नुते। अश्वत्था दक्षिणे रुद्रः पश्चिमे विष्णुरास्थितः ब्रह्मा चोत्तरदेशस्थः पूर्वे त्विन्द्रादिदेवताः स्कन्धोपस्कन्धपत्रेषु गोविप्रमुनयस्तथा मूलं वेदः पयो यज्ञः संस्थिता मुनिपुङ्गव पूर्वादिदिक्षु संयाता नदी नदशरोब्धयः तस्मात् सर्वप्रयत्नेन यश्वत्थं संश्रयेद् बुधः त्वं क्षीर्यफलकश्चैव शीतलश्च वनस्पते त्वामाराध्य नरो विन्द्यात् दैहिकामुष्मिकं फलम् चलद्दलाय वृक्षाय सर्वदाश्रितविष्णवे बोधिसत्वाय देवाय यश्वत्थाय नमो नमः। अश्वत्थ यस्मात् त्वयि वृक्षराज नारायणस्तिष्ठति सर्वकाले अतः श्रुतस्त्वं सततं तरूणां धन्योऽसि चारिष्टविनाशकोऽसि क्षीरदस्त्वं च येनेह येन श्रीस्त्वां निषेवते सत्येन तेन वृक्षेन्द्र मामपि श्रीर्निषेवताम्। एकादशात्मरुद्रोऽसि वसुनाथ शिरोमणिः नारायणोऽसि देवानां वृक्षराजोऽसि पिप्पल अग्निगर्भः समीगर्भो देवगर्भः प्रजापतिः हिरण्यगर्भो भूगर्भो यज्ञगर्भो नमोऽस्तु ते। आयुर्बलं यशो वर्चः प्रजा पशुवसूनि च ब्रह्म प्रज्ञां च मेधां च त्वं नो देहि वनस्पते सततं वरुणो रक्षेत् त्वामारादृष्टिराश्रयेत् परितस्त्वां निषेवन्तां तृणानि सुखमस्तु ते। अक्षिस्पन्दं भुजस्पन्दं दुःस्वप्नं दुर्विचिन्तनं शत्रूणां च समुत्थानं यश्वत्थ शमयप्रभो अश्वत्थाय वरेण्याय सर्वेश्वर्यप्रदायिने नमो दुःस्वप्ननाशाय सुस्वप्नफलदायिने मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः। यं दृष्ट्वा मुच्यते रोगैः स्पृष्ट्वा पापैः प्रमुच्यते यदाश्रयात् चिरञ्जीवी तमस्वत्थं नमाम्यहम्।
अश्वत्थ सुमहाभाग सुभग प्रियदर्शन इष्टकामांश्च मे देहि शत्रुभ्यस्तु पराभवम् आयुः प्रजां धनं धान्यं सौभाग्यं सर्वसम्पदं देहि देव महावृक्ष त्वामहं शरणं गतः ऋग्यजुः श्याममन्त्रात्मा सर्वरूपी परात्परः अश्वत्थो वेदमूलोऽसा वृषिभिः प्रोच्यते सदा ब्रह्मः गुरुः चैव दरिद्रो व्याधिपीडितः आवृत्य लक्षसङ्ख्यं तत्स्तोत्रमेतत्सुखी भवेत् ब्रह्मचारी हविष्यासि त्वदहशायी जितेन्द्रियः पापोपहत चित्तोऽपि व्रतमेतत्समाचरेत् एकहस्तं द्विहस्तं वा कुर्याद् गोमयलेपनम् अर्चेत् पुरुषसूक्तेन प्रणवेन विशेषतः मौनी प्रदक्षिणं कुर्यात् प्रागुप्तफलभाग् भवेत् विष्णोर्नाम सहस्रेण यच्युतस्यापि कीर्तनात् पदे पदान्तरं गत्वा करचेष्टा विवर्जितः वाचा स्तोत्रं मनोध्याने चतुरङ्गं प्रदक्षिणम् अश्वत्थः स्थापितो येन तत्कुलं स्थापितं ततः धनायुषां समृद्धिस्तु नरकात् तारयेत् पितॄन् अश्वत्थमूलमाश्रित्य शाकान्नोदकदानतः एकस्मिन् भोजिते विप्रे कोटिब्राह्मणभोजनम् अश्वत्थमूलमाश्रित्य जपहोमसुरार्चनात् अक्षयं फलमाप्नोति ब्रह्मणो वचनं यथा एवमासुवासितो सुवत्थः सदा सुवासाय कल्पते यज्ञार्थं क्षेदिते सुवत्थे यक्षयं स्वर्गमाप्नुयात् क्षिन्नो येन वृथा सुवत्थश्चेदिताः पितृदेवताः अश्वत्थः पूजितो यत्र पूजिताः सर्वदेवताः। ओ